ॐ श्रीगणेशाय नमः। अथ श्रीगजाननस्तोत्रम्। देवर्षि उवाच। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसखाप्रदत्तम् अमेय साङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुक्तं भजामः। मुनीन्द्रवन्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलाङ्गकं वै गजाननं भक्तियुतं भजामः। अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं ब्रह्मनाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः। जगत्प्रमाणं जगदीशमेवम् अगम्यमाद्यं जगदादिहीनम् अनात्मनामोहप्रदं पुराणं गजाननं भक्तियुतं भजामः। न पृथ्वीरूपं न जलप्रकाशं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः। न वैश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थं तमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः। गुणेशिकं नैव च बिन्दुसंस्थं न देहिनं बोधमयं न दुष्टिं सुयोगहीनं प्रवदन्ति तस्थं गजाननं भक्तियुतं भजामः। अनागतं त्रैवगतं गणेशं कथं तदाकारमयं वदामः। तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः। यदि त्वया नाथ कृतं न किञ्चित् तदा कथं सर्वमिदं भजामि। अतो महात्मानं चिन्त्यमेवं गजाननं भक्तियुतं भजामः। सुसिद्धिदं भक्तजनस्य देवं सकामिकानां सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रसेव्यं यसुरैः समानभावेन विराजयन्तम् अनन्तबाहुं मुषकध्वजं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजेक्षुरसे निवासं द्वन्द्वशयानेन च नासरूपं गजाननं भक्तियुतं भजामः। चतुःपदार्था विविध्यप्रकाशास्त एवं हस्ताः सचतुर्भुजं तम् अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः। महाकुमारूढं कालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायकमोहदं तं गजाननं भक्तियुतं भजामः। रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनाशं गजाननं भक्तियुतं भजामः। महेश्वरीशं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवं
अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्यं नरैर्लतावृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेकं गजाननं भक्तियुतं भजामः मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमन्मव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाय कृतास्तया तं गजाननं भक्तियुतं भजामः गजास्य बीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजानना त्वां गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुकाद्याः शुक्रादयो ये गणपस्तवे वै विकुण्ठिताः किं च वयं स्तुवीमो गजाननं भक्तियुतं भजामः श्रीवर्षि उवाच विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसखा प्रदत्तं अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः मुनीन्द्रवन्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलाङ्गकं वै गजाननं भक्तियुतं भजामः अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं ब्रह्मनाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः जगत्प्रमाणं जगदीशमेवम् अगम्यमाद्यं जगदादिहीनम् अनात्मनामोहप्रदं पुराणं गजाननं भक्तियुतं भजामः न पृथ्वीरूपं न जलप्रकाशं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः न वैश्वगं तैजसगं न प्राज्ञं समष्टिव्यष्टिस्थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः गुणेशिकं नैव च बिन्दुसंस्थं न देहिनं बोधमयं न दुष्टिं सुयोगहीनं प्रवदन्ति तस्थं गजाननं भक्तियुतं भजामः अनागतं त्रैवगतं गणेशं कथं तदाकारमयं वदामः तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः यदि त्वया नाथ कृतं न किञ्चित् तदा कथं सर्वमिदं भजामि अतो महात्मानं चिन्त्यमेवं गजाननं भक्तियुतं भजामः सुसिद्धिदं भक्तजनस्य देवं सकामिकानां सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः सुरेन्द्रसेव्यं यसुरैः समानभावेन विराजयन्तम् अनन्तबाहुं मुसखध्वजत्तं गजाननं
भक्तियुतं भजामः सदा सुखानन्दमयं जले च समुद्रजेक्षुरसे निवासं द्वन्द्वस्यानेन च नास्यरूपं गजाननं भक्तियुतं भजामः चतुःपदार्था विविध्यप्रकाशास्त एवं हस्ताः सचतुर्भुजं तम् अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढं कालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनासं गजाननं भक्तियुतं भजामः महेश्वरीशं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम् अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्यं नरैर्लतावृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेकं गजाननं भक्तियुतं भजामः मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमन्मव्ययं तं तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्याचनतस्तथैव गणेशरूपाय कृतास्तया तं गजाननं भक्तियुतं भजामः गजास्य बीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजानना त्वां गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुपाद्याः शुक्रादयो ये गणपस्तवे वै विकुण्ठिताः किं च वयं स्तुवीमो गजाननं भक्तियुतं भजामः श्रीवर्षि उवाच विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसखप्रदत्तम् अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः मुनीन्द्रवन्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलाङ्गकं वै गजाननं भक्तियुतं भजामः अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं ब्रह्मनाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः जगत्प्रमाणं जगदीशमेवम् अगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः न पृथ्वीरूपं न जलप्रकाशं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः न विश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थं थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः
गुणेशिकं नैव च बिन्दुसंस्थं न देहिनं बोधमयं न दुष्टिं सुयोगहीनं प्रवदन्ति तस्थं गजाननं भक्तियुतं भजामः अनागतं त्रैवगतं गणेशं कथं तदाकारमयं वदामः तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः यदि त्वया नाथ कृतं न किञ्चित् तदा कथं सर्वमिदं भजामि अतो महात्मानमचिन्त्यमेवं गजाननं भक्तियुतं भजामः सुसिद्धिदं भक्तजनस्य देवं सकामिकानां सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः सुरेन्द्रसेव्यं यसुरैः समानुभावेन विराजयन्तम् अनन्तबाहुं मुषकध्वजं गजाननं भक्तियुतं भजामः सदा सुखानन्दमयं जले च समुद्रजेक्षुरसे निवासं द्वन्द्वशयानेन च नासरूपं गजाननं भक्तियुतं भजामः चतुःपदार्था विविध्यप्रकाशास्त एवं हस्ताः सचतुर्भुजं तम् अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढं कालकालं विदेह योगेन च लभ्यमानम् अमायिनं मायकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनासं गजाननं भक्तियुतं भजामः महेश्वरीशं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम् अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्यं नरैर्लतावृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेकं गजाननं भक्तियुतं भजामः मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमन्मव्ययं तं तथापि देवं पुरुषंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्याचनतस्तथैव गणेशरूपाय कृतास्त्वया तं गजाननं भक्तियुतं भजामः गजास्य बीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजानना त्वां गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुकाद्याः शुक्रादयो ये गणपस्तवे वै विकुण्ठिताः किञ्च वयं स्तुवीमो गजाननं भक्तियुतं भजामः श्रीवर्षि उवाच विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसखाप्रदत्तम् अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः मुनीन्द्रवन्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं
विकारहीनं सकलाङ्गकं वै गजाननं भक्तियुतं भजामः अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं ब्रह्मनाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः जगत्प्रमाणं जगदीशमेवम् अगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः न पृथ्वीरूपं न जलप्रकाशं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः न वैश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः गुणेशिकं नैव च बिन्दुसंस्थं न देहिनं बोधमयं न दुष्टिं सुयोगहीनं प्रवदन्ति तस्थं गजाननं भक्तियुतं भजामः अनागतं त्रैवगतं गणेशं कथं तदाकारमयं वदामः तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः यदि त्वया नाथ कृतं न किञ्चित् तदा कथं सर्वमिदं भजामि अतो महात्मानं चिन्त्यमेवं गजाननं भक्तियुतं भजामः सुसिद्धिदं भक्तजनस्य देवं सकामिकानां सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः सुरेन्द्रसेव्यं यसुरैः समानुभावेन विराजयन्तम् अनन्तबाहुं मुषकध्वजत्तं गजाननं भक्तियुतं भजामः सदा सुखानन्दमयं जले च समुद्रजेक्षुरसे निवासं द्वन्द्वशयानेन च नासरूपं गजाननं भक्तियुतं भजामः चतुःपदार्था विविध्यप्रकाशास्त एवं हस्ताः सचतुर्भुजं तम् अनाथनाथं च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढं कालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनासं गजाननं भक्तियुतं भजामः महेश्वरीशं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम् अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्यं नरैर्लतावृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेकं गजाननं भक्तियुतं भजामः मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमन्मव्ययं तं
तथापि देवं पुरसंस्थितं तं गजाननं भक्तियुतं भजामः। वयं सुधन्या गणपस्तवेन तथैव मर्त्यार्चनतस्तथैव गणेशरूपाय कृतास्त्वया तं गजाननं भक्तियुतं भजामः। गजास्य बीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजानना त्वां गजाननं भक्तियुतं भजामः। पुराणवेदाः शिवविष्णुकाद्याः शुक्रादयो ये गणपस्तवे वै विकुण्ठिताः किं च वयं स्तुविमो गजाननं भक्तियुतं भजामः। श्रीवर्षि उवाच विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसखप्रदत्तं अमेयसाङ्ख्येन च लक्ष्मीशं गजाननं भक्तियुतं भजामः। मुनीन्द्रवन्यं विधिबोधहीनं सुबुद्धिदं बुद्धिधरं प्रशान्तं विकारहीनं सकलाङ्गकं वै गजाननं भक्तियुतं भजामः। अमेयरूपं हृदि संस्थितं तं ब्रह्माहमेकं ब्रह्मनाशकारम् अनादिमध्यान्तमपाररूपं गजाननं भक्तियुतं भजामः। जगत्प्रमाणं जगदीशमेवम् अगम्यमाद्यं जगदादिहीनम् अनात्मनां मोहप्रदं पुराणं गजाननं भक्तियुतं भजामः। न पृथ्वीरूपं न जलप्रकाशं न तेजसंस्थं न समीरसंस्थं न खेगतं पञ्चविभूतिहीनं गजाननं भक्तियुतं भजामः। न वैश्वगं तेजसगं न प्राज्ञं समष्टिव्यष्टिस्थं थमनन्तगं तं गुणैर्विहीनं परमार्थभूतं गजाननं भक्तियुतं भजामः। गुणेशिकं नैव च बिन्दुसंस्थं न देहिनं बोधमयं न दुष्टिं सुयोगहीनं प्रवदन्ति तस्थं गजाननं भक्तियुतं भजामः। अनागतं त्रैवगतं गणेशं कथं तदाकारमयं वदामः। तथापि सर्वं प्रतिदेहसंस्थं गजाननं भक्तियुतं भजामः। यदि त्वया नाथ कृतं न किञ्चित् तदा कथं सर्वमिदं भजामि। अतो महात्मानमचिन्त्यमेवं गजाननं भक्तियुतं भजामः। सुसिद्धिदं भक्तजनस्य देवं सकामिकानां सौख्यदं तम् अकामिकानां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रसेव्यं यसुरैः समानुभावेन विराजयन्तम् अनन्तबाहुं मुषकध्वजं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजेक्षुरसे निवासं द्वन्द्वशयानेन च नासरूपं गजाननं भक्तियुतं भजामः। चतुःपदार्था विविध्यप्रकाशास्त एवं हस्ताः सचतुर्भुजं तम् अनाथनाथं
च महोदरं वे गजाननं भक्तियुतं भजामः महाकुमारूढं कालकालं विदेहयोगेन च लभ्यमानम् अमायिनं मायकमोहदं तं गजाननं भक्तियुतं भजामः रविस्वरूपं रविभासहीनं हरिस्वरूपं हरिबोधहीनं शिवस्वरूपं शिवभासनासं गजाननं भक्तियुतं भजामः महेश्वरीशं च सुशक्तिहीनं प्रभुं परेशं परवन्द्यमेवम् अचालकं चालकबीजरूपं गजाननं भक्तियुतं भजामः शिवादिदेवैश्च खगैश्च वन्यं नरैर्लतावृक्षपशुप्रमुख्यैः चराचरैर्लोकविहीनमेकं गजाननं भक्तियुतं भजामः मनोवचोहीनतया सुसंस्थं निवृत्तिमात्रं यजमन्मव्ययं तं तथापि देवं पुरुषंस्थितं तं गजाननं भक्तियुतं भजामः वयं सुधन्या गणपस्तवेन तथैव मर्त्याचनतस्तथैव गणेशरूपाय कृतास्तया तं गजाननं भक्तियुतं भजामः गजास्य बीजं प्रवदन्ति वेदास्तदेव चिह्नेन च योगिनस्त्वां गच्छन्ति तेनैव गजानना त्वां गजाननं भक्तियुतं भजामः पुराणवेदाः शिवविष्णुकाद्याः शुक्रादयो ये गणपस्तवे वै विकुण्ठिताः किञ्च वयं स्तुवीमो गजाननं भक्तियुतं भजामः